ओम मुनित्रयं नमस्कृत्य भुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्य अस्माकं क्रमे तत्र 15 पाठः गतपाठः प्रवृत्तः। अस्मिन् 15 पाठे तत्र वयं सर्वादौ प्रधिशब्दविषये पठितवन्तः। प्रधिशब्दस्य स्त्रीलिङ्गे कथं रूपाणि भवन्ति। तत्र मूले एव उक्तं यत् प्रधिशब्दस्य तु वृत्तिकारादीनां मते लक्ष्मीवद्रूपं भवति इति। नाम लक्ष्मीशब्दस्य यथा रूपाणि तथा। अमिषसि तु तत्र यणं भवत्येव इति व्याख्यात्रा स्मारितम्। तेषां मतानुसारं नाम वृत्तिकारादीनां मतानुसारं पदान्तरं विनापि स्त्रियां वर्तमानत्वं नित्यस्त्रीत्वम् इति स्वीक्रियते इति स्वीकारात्। यद्यपि प्रधिशब्दे ध्यातृत्ववृत्तिनिमित्तकत्वं लिङ्गत्रये अपि भवति, तथापि पदान्तरं विना स्त्रियां यद्वर्तमानत्वं भवति तन्नित्यस्त्रीत्वं भवति इति तैः स्वीक्रियते। अतः कृत्वा तत्र नदीकार्याणि सम्भवन्ति, तानि च अस्माभिः दृष्टानि। कैयटमतं तु किञ्चित् तत्र भिन्नमेव भवति। सः तु स्पष्टं कथयति यत् लिङ्गान्तर अनभिधायकत्वं तद् इति, तद् नाम नित्यस्त्रीत्वम् इति। तदा तु यथा पुंसि तत्र प्रधिशब्दस्य रूपाणि अस्माभिः साधितानि, तद्वदेव अत्रापि प्रधिशब्दस्य रूपाणि भवन्ति, परिवर्तनं नास्ति। ततः प्रकृष्टाधीः इति कर्मधारयत्वेन समासपक्षे तु लक्ष्मीवदेव रूपाणि भवन्ति इत्यपि काचित् स्पष्टता प्राप्ता। अमीषसि च तत्र प्रत्ययः इति विशेषः भवति सर्वत्रापि, अर्थात् एरनेकाचो संयोगपूर्वस्य इत्यनेन तत्र यण् भवत्येव इति एतावान् विषयः अस्माभिः तत्र गतपाठे पठितः। तत्र अग्रे अधुना अस्माभिः विचारः कर्तव्यः वर्तते। वयं जानीमः दीर्घेकारान्तेषु शब्देषु वयं भवामः अजन्तस्त्रीलिङ्गप्रकरणे। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थम् आसीत्। कैयटमते ब्राह्मण्याम् आध्यै इति भाष्यप्रयोगस्तु बहुव्रीह्यभिप्रायेण नेयः, अतएव भाष्यात् नद्युतश्च इति कप् न इत्याहुः इति इमाः पङ्क्तयः समन्वयेन पूर्वकम् अस्माभिः तत्र पठिताः। इत्येवञ्च अजन्तस्त्रीलिङ्गप्रकरणस्य अयं 15 पाठः गतपाठः सम्पन्नः। अधुना तावत् अजन्तस्त्रीलिङ्गप्रकरणस्य 16 पाठः तत्र भवति आरब्धः। तत्र अग्रे सुधीशब्दविषये का व्यवस्था अस्ति तद् इदानीं चर्च्यते। कथयति सुष्ठुधीर्यस्याः इति व्याख्याता मूलं प्रति इङ्गितं करोति। सुष्ठुधीः यस्याः सुष्ठुध्यायति वा इति विग्रहे
वृत्तिकारमते सुधीः श्रीवत्, सुधीः इति रूपं श्रीवदेव भवति इति वृत्तिकारमते उच्यते। व्याख्याता तत्र कथयति सुष्ठु धीः यस्याः इति सुष्ठु ध्यायति इति उभयविधविग्रहे पदान्तरं विना स्त्रियां वर्तमानत्वं नित्यस्त्रीत्वम् इति वृत्तिकारादिमते सुधीशब्दस्य नित्यस्त्रीलिङ्गत्वेन नेयङ्वङ् स्थानावस्थ्री इति नदीत्वनिषेधात् इति ह्रस्वश्च इति वामि इति च शीशब्दवत् रूपाणि प्रत्येतव्यानि इति। एवं खलु श्रीशब्दस्य यथा रूपाणि भवन्ति तद्वदेव अत्रापि रूपाणि वक्तव्यानि। तर्हि नित्यस्त्रीलिङ्गत्वं यदि अस्ति तर्हि नेयं स्थानावस्थ्री इत्यनेन नदीत्वस्य निषेधः वक्तव्यः वा अनिषेधः वक्तव्यः? नाम सः यद्यपि नदीत्वस्य निषेधः क्रियते खलु, परन्तु नित्यस्त्रीलिङ्गत्वं यदि अस्ति तर्हि तु नदीत्वं भवेदेव किल। वा न वा? सम्यक् यतोहि अग्रे अत्र उक्तं न भूसु धियोः इति गणनिषेधे समग्रं पठित्वा विषयः स्पष्टता यास्यति। पुनः पठामः इतः। नाम सुष्ठुधिः यस्याः इति सुष्ठु ध्यायति इति उभयविधविग्रहेऽपि पदान्तरं विना स्त्रियां वर्तमानत्वं नित्यस्त्रीत्वम् इति वृत्तिकारादिमते सुधीशब्दस्य नित्यस्त्रीलिङ्गत्वेन नित्यस्त्रीलिङ्गं तद् नित्यस्त्रीलिङ्गशब्दः सः इति कृत्वा वृत्तिकारादिमते सम्यक् नेयं स्थानावस्थ्री इति नदीत्वनिषेधात्, नाम नदीत्वं तत्र न भवति, नदीसंज्ञा न भवति। इति ह्रस्वश्च इति वामि इति च श्रीवद्रूपाणि प्रत्येतव्यानि, नाम श्री शब्दस्य यथा रूपाणि भवन्ति तद्वद्रूपाणि अत्रापि अवगन्तव्यानि। कुतः कथयति न भूसु धियोः इति यण्निषेधे इयङ् एव प्रवृत्तिरिति भावः, इयङः इति कर्तव्यं तत्र। मम टीकायाम् इयङ् इत्यत्र ङकारः हल् जातः वर्तते, हल् रूपः। वस्तुतः तत्र इयङः इति षष्ठ्यन्तम् अस्ति, शाकल्यलोपेन विसर्गः न च श्रूयते। इयङः एव प्रवृत्तेरिति भावः। न भूसु धियोः इति तत्र यणः निषेधः क्रियते खलु, अतः इयङ् प्रवर्तते एव। इयङ् प्रवर्तते तर्हि सुधी शब्दः इयङ् स्थाने सञ्जातः। इयङ् स्थानः यदि सः सञ्जातः तर्हि नेयोङ् स्थानावस्थ्री इत्यस्य प्रवृत्तिः भवत्येव खलु। इत्यस्य प्रवृत्तिः यदि भवति तर्हि नदीत्वस्य निषेधः भवति, परन्तु ङिति ह्रस्वश्च वामि, ङिति ह्रस्वश्च अस्माभिः पूर्वं सूत्रं पठितं, वामि इत्यपि पठितं। तत्र ङिति ह्रस्वश्च नाम ङिति परतः तत्र दीर्घ ईकारान्ताः ऊकारान्ताश्च ये भवन्ति ते, अपि च ह्रस्व ईकारान्ताः ह्रस्व उकारान्ताः च ये भवन्ति तेषां विकल्पेन नदीसंज्ञा भवति। इयङोङ् स्थानौ स्त्रीशब्दभिन्नौ नित्यस्त्रीलिङ्गौ ईदूतौ ह्रस्वौ च इवर्णो वर्णौ स्त्रियां वा नदीसंज्ञौ स्तः इति परेति इति ह्रस्वश्च इत्यस्य अर्थो भवति। सम्यक्। वामि इत्यत्र एतेन उच्यते इयङोङ् स्थानौ स्त्रियाख्यौ यौ आमि वा नदीसंज्ञौ स्तः न तु स्त्री इति च तत्र उच्यते। अतः प्रकृते तदेव नाम लक्ष्मीवत् रूपाणि अत्र भवन्ति। लक्ष्मीशब्दस्य यथा अस्माभिः रूपाणि साधितानि तद्वत्। प्रथीः प्रथ्यौ प्रथ्यः
तर्हि अत्र नाम तदेव न भूसुधियोः इत्यनेन तत्र यणः निषेधः क्रियते किल, अतः इयङः एव तत्र प्रवृत्तिः भवति। तर्हि सुधीः इयं तर्हि यदि प्रवर्तेत तर्हि तु अजादिविभक्ति परतः इयङादेशः स्यात् खलु। एवं किल। तर्हि लक्ष्मीवद्रूपाणि सर्वात्मना भवन्ति इति तु नास्ति। अतः क्वचित् लक्ष्मीवत् रूपाणि भवन्ति इति अत्र अवगन्तव्यम्। अतः सुधीः सुधियौ सुधियः नाम अजादिविभक्तिः यदा परतः भवति तदा इयङादेशः भवत्येव। यथा यणः निषेधः न भूसुधियोः इत्यनेन अत्र कृतः वर्तते, अतः कृत्वा। तर्हि सुधीः स्त्रीलिङ्गे सुधीः सुधियौ सुधियः, सम्बोधने हे सुधीः हे सुधियौ हे सुधियः, द्वितीया सुधियं सुधियौ सुधियः, तृतीया सुधिया सुधीभ्यां सुधीभिः, चतुर्थ्याम् एकवचने नित्सुपरेषु विकल्पेन नदीसंज्ञा भवति। अतः नदीत्वपक्षे आडागमः, तदभावपक्षे तु आडागमः न भवति। अतः सुधियै सुधिये इति रूपद्वयं भविष्यति। इयं तु भवत्येव। सुधीभ्यां सुधीभ्यः पञ्चमी, सुधियाः सुधियः सुधीभ्यां सुधीभ्यः षष्ठी, सुधियाः सुधियः सुधियोः वामी षष्ठी बहुवचने विकल्पेन रूपद्वयं भविष्यति। तत्र विकल्पेन नदी संज्ञा उक्ता खलु वामी इत्यनेन। अतः नदीत्वपक्षे नुड् भविष्यति सुधीनां, तदभावपक्षे सुधियाम् इति रूपं भविष्यति। सप्तम्याम् एकवचने सुधियां सुधी, नदीत्वपक्षे सुधियां, तदेव ङेनां नद्यां नेभ्यः नद्याः इत्यादिकं भवति। सुधी तदभावपक्षे सुधी इति रूपं भवति। द्विवचने सुधियोः, बहुवचने च सुधीषु इत्येवं रीत्या रूपाणि अत्र सुधीशब्दस्य ज्ञातव्यानि। समीचीनम्। अग्रे कथयति मतान्तरे तु पुंवत् इति मूले उक्तवान् खलु। मतान्तरे तु पुंवत् तद्व्याख्याति ग्रन्थकारः। कथयति लिङ्गान्तरानभिधायकत्वं नित्यस्त्रीत्वम् इति कैयटमते तु त्रिलिङ्गतया नदीत्वाभावात् पुंवदेव रूपम् इत्यर्थः। पुंवदेव रूपं तत्र भवति इति। तर्हि तत्र तु सुधीशब्दः यथा अस्माभिः पूर्वं साधितः तद्वदेव रूपाणि। सुधिः सुधियौ सुधियः, हे सुधिः हे सुधियो हे सुधियः, सुधिं सुधियौ सुधियः, सुधिया सुधिभ्यां सुधिभिः, सुधिये सुधिभ्यां सुधिभ्यः, सुधियः सुधिभ्यां सुधिभ्यः, सुधिभ्यः सुधियः सुधियोः सुधियां। यतः अधुना नदीत्वं नास्ति क्वापि कैयटमते, यत्र पुंवद एव रूपाणि भवन्ति। सुधी सुधियोः सुधीषु एवं रीत्या कैयटमते अत्र रूपाणि पुंवदेव ज्ञातव्यानि। समीचीनम्। तर्हि सुष्ठु ध्यायति अथवा सुष्ठु धीः यस्याः इति विग्रहद्वये अस्माभिः एवं रीत्या रूपाणि अत्र दृष्टानि। अग्रिमविचारं प्रति प्रवेशयन्नस्ति अस्मान् ग्रन्थकारः। कथयति तत्र ननु सुधीशब्दे बहुव्रीहिप्रवृत्तेः प्राक् धीशब्दस्य नित्यस्त्रीलिङ्गत्वात्, नाम बहुव्रीहिपक्षे तत्र चिन्तनं क्रियमाणं वर्तते। ननु सुधीशब्दे बहुव्रीहिप्रवृत्तेः प्राक् धीशब्दस्य नित्यस्त्रीलिङ्गत्वात् प्रथमलिङ्गग्रहणञ्च इति नदीत्वं दुर्वारम् इति चेत् सत्यं। सत्यं नदीत्वं प्रथमलिङ्गग्रहणञ्च यदि बहुव्रीहिः क्रियते सुष्ठु धीः यस्याः
एवं खलु। तर्हि प्रथमलिङ्गग्रहणं च इति यदि क्रियते यतो हि धीशब्दः तु नित्यस्त्रीलिङ्गः एव, कथयति इति चेत् सत्यं यस्य वृत्तेः प्राग् नदीत्वं दृष्टं, नाम वृत्तेः प्राग् नाम समासवृत्तेः प्राग् विग्रहवेलायां यस्य नदीत्वं दृष्टं तस्य उपसर्जनत्वेपि नदीत्वम् अतिदिश्यते। तस्य उपसर्जनत्वे सत्यपि नदीत्वम् अतिदिश्यते। केन? प्रथमलिङ्गग्रहणं च इति पूर्वं पठितं खलु। कथयति इह वृत्तेः प्राग् धीशब्दस्य केवलस्य एकाच्त्वात्, तस्य एकाच्त्वं वर्तते समासवृत्तेः पूर्वं, नाम विग्रहवेलायां धी इत्यत्र एकः एव खलु अच् अस्ति, एवं खलु। कथयति यणभावे, नाम यणः प्रवृत्तिः न भवति। यदा एरनेकाचो संयोगपूर्वस्य इत्यनेन अनेकाचः एव यण उच्यते। यणभावे इयं योग्यतया, नाम तस्य इयं भवेदेव, एवं खलु। इयं स्थानत्वं तस्य अस्ति एव, इयं योग्यतया नेङ्वं स्थानावस्त्री इति नदीत्वनिषेधात्, नदीत्वं न प्रवर्तते तत्र, वृत्तावपि न तदतिदेशः इत्यास्तां तावत्। वृत्तौ अर्थात् समासवृत्तौ अपि तस्य अतिदेशः न सम्भवति इति आस्तां तावत्, नाम अरमेतेन विचारेण। एवं खलु। नाम नदीत्वं नास्ति तर्हि वृत्तावपि नदीत्वं न भविष्यति। वृत्तावपि नाम समासवृत्तावपि नदी संज्ञाम् आश्रित्य यानि कार्याणि प्रवर्तन्ते तानि न भवन्ति इति। तर्हि पुंवदवे एव रूपाणि अत्रापि भविष्यन्ति इति भावः। सम्यक्। इदानीं प्रादिसमासपक्षेपि चिन्तनं कुर्वन् अस्ति। पूर्वं तु उपपदसमासपक्षे चिन्तनं कृतम्, अपि च बहुव्रीहिसमासपक्षे अपि चिन्तनं कृतं। सुष्ठुधीः यस्याः सुष्ठुध्यायति या, सुष्ठुधीः यस्याः इत्यत्र बहुव्रीहिः अस्ति, सुष्ठुध्यायति इत्यत्र उपपदसमासः वर्तते। कुम्भं करोति कुम्भकारः इतिवत्। इदानीं प्रादिसमासपक्षे अपि चिन्तनं क्रियते, यतः एकस्य शब्दस्य बहुधा विग्रहाः सम्भवन्ति किल। तर्हि प्रादिसमासपक्षे तत्र उच्यते सुष्ठुधीः इति विग्रहेतु श्रीवदेव इति मूले पश्यन्तु। सुष्ठुधीः इति विग्रहेतु श्रीवदेव, नाम शोभना चासु धीश्च, एवं किल। कथयति मतद्वयेपि नित्यस्त्रीलिङ्गत्वात् इति भावः। नाम मतद्वयेपि तत्र नित्यस्त्रीलिङ्गत्वं भवति, अतः तत्र नित्यस्त्रीलिङ्गत्वे सति श्रीवदेव रूपाणि तत्र भवन्ति इति भावः। इयं तु भविष्यत्येव किल। अतः वृत्तिकारमते यानि रूपाणि अस्माभिः पूर्वं साधितानि तद्वदेव अत्रापि रूपाणि भविष्यन्ति अथवा साधनीयानि इति। सुधिः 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 हे सुधिः हे सुधिः हे सुधियः सुधियं सुधिः सुधियः सुधियः सुधीभ्यां सुधीभिः सुधियै सुधिये, अत्र रूपद्वयं श्रीवत्। सुधीभ्यां सुधीभ्यः सुधियाः सुधियः सुधीभ्यां सुधीभ्यः सुधियः सुधियः सुधियो सुधीनां सुधियां, षष्ठीद्विवचने अपि रूपद्वयं। सुधियाः सुधियः सुधियोः सप्तम्यां सुधियां सुधिः सुधियोः सुधीषु इत्येवं रीत्या रूपाणि अत्र अवगन्तव्यानि। समीचीनम् इति कश्चन विशेषः। प्रधी इति शब्दे अपि च तत्र सुधी इत्यस्मिंश्च शब्दे अस्माभिः अत्र दृष्टः। समीचीनम्। अधुना अग्रे यस्य शब्दस्य विषये उच्यमानं वर्तते तत्र वयं दृष्टिं कुर्मः। कथयति
ग्रामणीः पुंवदिति मूले उक्तं खलु। ग्रामणीः पुंवत् ग्रामं नयति, तर्हि ग्रामं नयति इति सः कश्चन जनः अपि भवितुम् अर्हति, अथवा ग्रामं प्रति नयति सा यदि काचित् वर्तते तर्हि रूपाणि तत्र कथं स्युः इति खलु जिज्ञासा जायते। अतः तत्र कथयति पुंसि यथा अस्माभिः रूपाणि साधितानि तद्वदेव अत्रापि रूपाणि भवन्ति इति। समीचीनं। तर्हि तत्र कथयति अग्रे स्त्रियामिति शेषः, नाम स्त्रियामपि पुंवदेव रूपाणि भवन्ति इति अग्रे कथयति। ननु ग्रामं नयति नियमयति, नयति नयति अर्थात् नियमयति इति ग्रामणीशब्दस्य प्रधिशब्दवत् पदान्तरं विनापि स्त्रियां वर्तमानत्वात् नित्यस्त्रीलिङ्गत्वात् न दीर्घकार्यसत्वात् क्षन्तव्यः नित्यस्त्रीलिङ्गत्वात् नदीकार्यसत्वात् पुंवदिति कथमित्यत आह। नाम पुंवत् रूपाणि अत्र कथम्, अत्रापि पदान्तरं विना अपि स्त्रियां वर्तमानत्वं स्त्रीलिङ्गत्वम् इति वृत्तिकारमतं पुरस्कृत्य कुतो वा न अत्रापि स्त्रीवत् नाम लक्ष्म्यादिवत् रूपाणि उच्चेरन्। कथं पुंवद रूपाणि नाम ग्रामणीशब्दः पुंसि यः उक्तः तद्वदेव रूपाणि भवन्ति इति कथमुच्यते इति तत्र समाधानं कथयति। ग्रामनयनस्येति मूले पश्यन्तु। ग्रामनयनस्य उत्सर्गतः पुंधर्मतया पदान्तरं विनापि स्त्रियाम् अप्रवृत्तेः इति कथयति। ग्रामनयनस्य लोके उत्सर्गतः नाम सामान्यतः पुंधर्मतया नाम कस्यचित् पुरुषस्य एव सः धर्मः भवति। पुंधर्मतया ब्राह्मणी इत्यादि पदान्तरसमव्याहारं विना नाम एषा ब्राह्मणी ग्रामणीः वर्तते इति एतादृशपदान्तरं विनापि स्त्रीलिङ्ग अप्रतीतेः नाम स्त्रीलिङ्गस्य तत्र प्रतीतिरेव न भवति, अप्रतीतेः वृत्तिकारादिमते अपि नित्यस्त्रीलिङ्गत्वाभावान् नदीत्वन्नेत्यर्थः। वृत्तिकारादिमते नित्यस्त्रीलिङ्गत्वं तत्र नास्ति इति कृत्वा नदीत्वं तत्र न भवति इत्यर्थः। एवं खलु। नाम सामान्यतः ग्रामं नयति अर्थात् नियमयति अर्थात् तादृशनियमनं कस्यचित् पुरुषस्य धर्मः भवति उत्सर्गतः, परन्तु अपवादतः काचित् स्त्री अपि तादृशं कार्यं कुर्वती वर्तते, ग्रामं नियमयति वर्तते, नियमयन्ती वर्तते, तर्हि तत्र पुंवदेव रूपाणि भवन्ति, तत्र परिवर्तनं नास्ति। अतः ग्रामणीः ग्रामण्यौ ग्रामण्यः, हे ग्रामणीः हे ग्रामण्यौ हे ग्रामण्यः, ग्रामण्यं ग्रामण्यौ ग्रामण्यः, ग्रामण्या ग्रामणीभ्यां ग्रामणीभिः, ग्रामण्ये ग्रामणीभ्यां ग्रामणीभ्यः, ग्रामण्यः ग्रामणीभ्यां ग्रामणीभ्यः, ग्रामण्यः ग्रामण्योः ग्रामण्यां, ग्रामण्यां ग्रामण्योः ग्रामणीषु। एवं रीत्या पुंसि यानि रूपाणि अस्माभिः साधितानि तान्येव रूपाणि अत्रापि भवन्ति इति भावः। सम्यक्। एषा तद् युक्त्या पुंवत् रूपाणि भवन्ति इति उक्तं। नाम प्रसिद्धः धर्मः ग्रामस्य नियमनं कर्तव्यम् इति यः धर्मः प्रसिद्धः वर्तते सः उत्सर्गतः नाम सामान्यतया तत् कर्म पुरुषाः एव कुर्वन्ति, अपवादतः यदि स्त्री काचित् कुर्वती वर्तते तर्हि तस्याः कृते ग्रामणीशब्दः यदि प्रयोक्तव्यः तर्हि सोऽपि पुंसि एव भवति इति भावः। अतः पदान्तरसमविहारं विना तत्र स्त्रीलिङ्गत्वस्य प्रतीतिरेव नाम प्रतीतिः नाम स्त्रीलिङ्गत्वं नित्यस्त्रीलिङ्गत्वं भवति इति यत् वृत्तिकारादिभिः उच्यते तदपि यत्र न सङ्गच्छते न प्रवर्तते इति।
यतः तादृशप्रवृत्तिः पुरुषे एव दृश्यते। ग्रामनियमनप्रवृत्तिः इति। यद्यपि अत्र मतभेदः अपि भवितुम् अर्हति, नैव ग्रामस्य नियमनं पुरुषाः न स्त्रियः अपि कुर्वन्ति, परन्तु प्रसिद्धः कश्चन व्यवहारः उच्यमानः वर्तते। अद्यत्वे यदि पश्यामः तर्हि परिवेशः परिवर्तितः वर्तते। अद्यत्वे तु ग्रामस्य नियन्त्र्यः आधिक्येन स्त्रियः एव दृश्यमानः वर्तन्ते। यतः भवन्तः पश्यन्ति चेत् तत्र यदा निर्वाचनानि भवन्ति, ग्राममुख्यचयनं यदा जायते, तदा पदद्वयं विशेषेण तत्र स्त्रियाः कृते एव आरक्षितं भवति आदौ एव। नाम तयोः स्त्रीणां कृते आद्यतया अधिकारः दीयते। भवत्यः नियन्त्र्यः भविष्यन्ति अस्य ग्रामस्य, अतः भवत्यः अत्र अर्हाः वर्तन्ते, आवेदयन्तु। भवतीषु एव काचित् ग्रामस्य नियन्त्री स्यात्। सा सम्मानदृष्टिः वर्तते। पुराकाले तावत् सः प्रसिद्धः व्यवहारः पुरुषैरेव क्रियते स्म इति कृत्वा ग्रन्थकारेण तथा अत्र प्रतिपादितं। परिवेशानुसारम् अर्थान्तरमपि गृहीतुं शक्यं। पक्षे लक्ष्मीवदरूपाणि अपि अत्र कदाचित् वक्तुं शक्येरन्। वक्तव्यान्येव इति न वदामि, शक्येरन्। यतोहि लोके यथा शब्दपरिपाठी अथवा यथा व्यवहारः जायमानः वर्तते, तदनुगुणं किल व्याकरणादीनि शास्त्राणि अपि प्रवर्तन्ते। अत एव च एतेषां सर्वकालिकत्वम् अविच्छिन्नरूपेण प्रवर्तमानं च वर्तते। भवतु। अग्रे कथयति, एवमिति व्याख्याता इङ्गितं करोति। मूले पश्यामः। एवं खलपवनादेः अपि पुंधर्मत्वम् औत्सर्गिकं बोध्यम् इति कथयति। खलपवनकटप्रवणादिक्रियाणामपि खलं पुनातीति खलपूः, कटं प्रवतीति कटप्रूः इत्यादीनि रूपाणि पठितानि खलु अस्माभिः पूर्वम्। एवं खलु कथयति। इत्यादिक्रियाणामपि पुरुषकर्तव्यत्वम् औत्सर्गिकं सामान्यतः सिद्धम्। एवं खलु औत्सर्गिकत्वं तेषां सामान्यतया सिद्धं भवति इति भावः। कथयति। अतः खलप्रूः कटप्रूः इत्यादिशब्दानामपि स्त्रियां वृत्तिकारादिमतेऽपि नित्यस्त्रीत्वं न इति। नाम खलं पुनाति, नाम खलपवनम् इति क्रियां प्राधान्येन पुरुषाः कुर्वन्ति स्म। कटप्रवणम् इति क्रियामपि प्राधान्येन पुरुषाः कुर्वन्ति स्म। अतः कोऽर्थः? अतः पुंवदेव रूपम् इत्यर्थः। अतः ऊकारान्ताः ये शब्दाः वर्तन्ते स्त्रियां खलपूः कटप्रूः, तेषां तत्र पुंवदेव रूपाणि तत्र बोध्यानि इति भावः। यद्यपि वयं तत्र तन्नाम ईकारान्तान् शब्दान् पठन्तः स्मः, समीचीनं। तथापि अत्र प्रसङ्गवशात् इदम् उक्तम्। एवं खलु ऊकारान्तशब्दानां यथाक्रमम् अग्रे विमर्शः करिष्यते, परन्तु अत्र कः प्रसङ्गः नाम पुंधर्मत्वम् औत्सर्गिकं वर्तते। यथा ग्रामस्य नियमनम् इति पुंधर्मः प्रसिद्धः, एवमेव खलपवनक्रिया कटप्रवणक्रिया च इत्यपि कश्चन पुंधर्मः वर्तते। अतः
अत्रापि तत्र पुंवदेवरूपाणि वक्तव्यानि। कथयति इत्यादिशब्दानामपि स्त्रियां वृत्तिकारादिमतेपि नित्यस्त्रीत्वं न भवति, अतः नदीत्वमपि अत्र न भवति, अतः पुंवदेवरूपाणि। खलपूः खलप्पो खलप्वः, हे खलपूः हे खलप्पो हे खलप्वः, खलप्वं खलप्पो खलप्वः, खलप्वा खलु खलपूभ्यां खलपूभिः, खलप्वे खलपूभ्यां खलपूभ्यः, खलप्वः खलपूभ्यां खलपूभ्यः, खलप्वः खलप्वोः खलप्वां सप्तमी, खलप्वी खलप्वोः खलपूषु इति पुंसि यथा रूपाणि तद्वदेव स्त्रियामपि अत्र द्रष्टव्यानि। यदि अपवादतया काचित् स्त्री खलपवनक्रियां कुर्वती वर्तते अथवा कटप्रवणक्रियां कुर्वती वर्तते, एवमेव कटप्रू इत्यत्रापि एवमेव रूपाणि। कटप्रूः कटप्रुवौ कटप्रुवः, तत्र प्रायः नाम उवङादेशः प्रवृत्तः वा इति द्रष्टव्यं। सत्यं कटप्रू इत्यत्र उवङादेशः प्रवर्तते, तत्र यण न भवति। अचिष्णुधातुपूर्वं योर्यङो, यतः संयोगपूर्वकत्वं वर्तते। एरनेकाचः असंयोगपूर्वकत्वं खलु अपेक्षितम्, अतः प्रू इत्यत्र संयोगः वर्तते। अतः तत्र कटप्रूः कटप्रुवौ कटप्रुवः, कटप्रुवं कटप्रुवौ कटप्रुवः, कटप्रुवा कटप्रूभ्यां कटप्रूभिः, कटप्रुवे कटप्रूभ्यां कटप्रूभ्यः, कटप्रुवः कटप्रुवोः पंचमी, कटप्रुवः कटप्रूभ्यां कटप्रूभ्यः, षष्ठी कटप्रुवः कटप्रुवोः कटप्रुवां सप्तमी, कटप्रुवी कटप्रुवोः कटप्रूषु इत्येवं रीत्या अत्रापि रूपाणि अस्माभिः पुंसि यथा साधितानि तद्वत् अत्रापि रूपाणि भवन्ति इति भावः। समीचीनम् इति कश्चन विशेषः प्रकृते वर्तते। इदानीं यद्यपि तदुक्तमेव अत्र पुंधर्मम् औत्सर्गिकं भवति इति कथनाय केवलम् अत्र खलपवनादिक्रियाः स्मृताः वर्तते, तद्व्याजेन ऊकारान्तशब्दद्वयम् अत्र अस्माभिः किञ्चित् चर्चितं। यद्यपि क्रमानुसारं तु ऊकारान्ताः शब्दाः अग्रे आगमिष्यन्ति, तत्र अवधानं कर्तव्यं। सम्यक् कथयति व्याख्याता इति ईदन्ताः, नाम एवं रीत्या अत्र ईदन्ताः शब्दाः स्त्रीलिङ्गे सम्पन्नाः भवन्ति। इदानीं वयं जानीमः अग्रे क्रमः भवति उकारान्तानाम्, अतः कथयति अथ उदन्ताः निरूप्यन्ते इति। उदन्तशब्दाः नाम ह्रस्व उकारान्ताः शब्दाः निरूप्यन्ते। कथयति धेनुर्मतिवदिति मूले उक्तं खलु, धेनुर्मतिवत्। धेनुशब्दः यः वर्तते सः मतिशब्दवत् एव भवति इति भावः। तर्हि मतिशब्दस्य यथा अस्माभिः रूपाणि साधितानि तद्वत् अत्रापि ह्रस्व इकारान्तः सः शब्दः नीतिह्रस्वश्च इत्यनेन अस्माभिः तस्य विकल्पेन नदीसंज्ञा दृष्टा नीतिपरतः। समीचीनं। किञ्च तत्र अन्यानि अपि कार्याणि यथा कृतानि तद्वदत्र कृतानि। तत्र इकारः अस्ति, अत्र उकारः अस्ति, एतावानेव भेदः। अतः प्रथमा तत्र तदेव व्याख्याता कथयति उकारस्य ओकारः गुणः अवादेशः इत्यादिविशेषस्तु सुगमः इति भावः। नाम प्रथमायां धेनुः इति एकवचने, द्विवचने धेनुः, बहुवचने धेनवः इति। एवं खलु। तर्हि धेनु जस्, जसि परतः गुणः भवति, धेनो अस् अवादेशः, धेनवस् धेनव अस् धेनवस् सस्य ऋत्विसर्गे सति धेनवः इति रूपं सिद्धं भवति। सम्बोधने हेमते इतिवत्, हे धेनो इतिवत् ह्रस्वस्य गुणः इति भवति। हे धेनो, हे धेनुं, हे धेनवः इत्येवं रूपाणि। द्वितीया धेनुं, धेनू, धेनूः
मतिं मती मतीः तद्वत् यत् कार्यं तत्र इकारस्य जातं तद् अत्र उकारस्य भविष्यति तावदेव। तृतीया धेन्वा धेनुभ्यां धेनुभिः मत्या तद्वत् धेन्वा। चतुर्थी अत्र ङित् परतः भवति, अतः विकल्पेन नदीसंज्ञा नदीत्वपक्षे तदेव आणुनद्याः इति भविष्यति। वृद्धौ सत्यां धेन्वै यणि च वृद्धौ यणि च धेन्वै इति रूपं भवति। पक्षे घेर्ङिति इति भवति, यथा घिसंज्ञा पक्षे भवति, अतः गुणे सति धेनो ए अवादेशः धेनव् ए धेनवे इति रूपं भवति। तथा धेनुभ्यां धेनुभ्यः। पञ्चम्यां धेन्वाः धेनोः धेनुभ्यां धेनुभ्यः। षष्ठ्यां धेन्वाः धेनोः धेन्वोः ओसि परतः धेन्वोः। बहुवचने धेनूनां ह्रस्वनद्यापो इत्यनेन नुडागमः भवत्येव आमः, अतः धेनूनाम् इति रूपं भवति। सप्तम्यां धेन्वां धेनौ धेन्वोः धेनूषु इति रूपं भवति। सम्बोधने हेदेः सम्बोधनम् उक्तमेव अस्तु। तर्हि वयं यान् कान् अपि उकारान्तान् शब्दान् नाम ह्रस्वोकारान्तान् शब्दान् पश्येम, तेषां सर्वेषामपि रूपाणि धेनुशब्दवदेव अवगन्तव्यानि। धेनुशब्दस्य च रूपाणि मतिशब्दवदेव भवन्ति इति तत्र अवगन्तव्यं। बहवः शब्दाः तत्र उकारान्ताः अन्येपि वर्तन्ते, रज्जु, रेणु, तनु, हनु इत्यादयः शब्दाः बहवः सन्ति, ये शब्दाः स्त्रीलिङ्गे वर्तन्ते उकारान्ताः। समीचीनम्। उकारान्तेषु शब्देषु अस्माभिः तत्र अजन्तपुल्लिङ्गप्रकरणे अपि पठितं। क्रोष्टुशब्दः एकः विशेषः पठितः, यस्य स्थाने त्रिजवद्भावः भवति। क्रोष्टुशब्दः क्रोष्टृ इति शब्दवत् सम्पद्यते इति पठितं खलु, तद् सन्दर्भे इदानीमग्रे उच्यमानं वर्तते। कथयति, अथ क्रोष्टुशब्दस्य स्त्रियां विशेषमाः नाम उकारान्तः यः क्रोष्टुशब्दः वर्तते तस्य स्त्रीलिङ्गे कथं रूपाणि भवन्ति इति कश्चन विशेषः अत्र उच्यमानः वर्तते। सूत्रं वर्तते स्त्रियाञ्च, सूत्रे द्वे पदे स्तः। स्त्रियाम् इति सप्तम्यन्तं पदं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। च इति तु अव्ययपदं तत्र भवति। कथयति व्याख्याता, त्रिजुतक्रोष्टुः इत्यनुवर्तते, तस्य अनुवर्तनमत्र भवति। अग्रे च स्मारयति, रूपादिदेशोऽयम् इत्युक्तम् इति तत्रैव उक्तम्, अयं रूपादिदेशः वर्तते। तत्र च अर्थकृत आन्तर्यवशात् त्रिजन्तः क्रोष्टृ इति शब्दः एव, नाम कृशधातोः त्रिजन्तः क्रोष्टृ इति ऋकारान्तः यः सम्पद्यते स एव त्रिजुतभावेन भवति। अन्ये तु सर्वेपि त्रिजन्ताः वारिताः भवन्ति इति तत्रैव अस्माभिः दृष्टम्। अग्रे कथ्यते, तदाह स्त्रीवाचीत्यादिना मूलसूत्रार्थः अवलोकनीयः, अनुवृत्तिः विचारिता। अतः स्त्रीवाची क्रोष्टशब्दः त्रिजन्तवद्रूपं लभते, त्रिजन्तवद्रूपं प्राप्नोति इति भावः। अत्र विकल्पादिकं नास्ति। कथयति व्याख्याता, तथा च स्त्रियाम् उदन्तः क्रोष्टशब्दः नास्त्येव। यथा पूर्वं तु अस्माभिः क्रोष्टशब्दः तस्य नाम सर्वनामस्थानप्रत्यये परतः तत्र त्रिजुतभावः भवति। तृतीयातः आरभ्य विकल्पेन त्रिजुतभावः भवति, अजादिविभक्तौ परतः इत्यादिकं यद्दृष्टं तथा अत्र नास्ति। अत्र तु सर्वात्मना क्रोष्टशब्दस्य त्रिजुतभावः सर्वत्रापि भवति,
सर्वनामस्थानसंज्ञकः प्रत्ययः परतः भवतु वा यः कोऽपि वा प्रत्ययः परतः भवतु अतः क्रोष्ठशब्दः त्रिद्वद्भावं प्राप्नोत्येव। अतः स्त्रियां क्रोष्ठशब्दः उकारान्तः नास्त्येव कथयति अग्रे व्याख्याता, किन्तु क्रोष्टृ इति ऋदन्तः एवेति फलितं, ऋकारान्तः एव क्रोष्ठशब्दः भवति इति भावः। समीचीनं। तर्हि क्रोष्टृ इति ऋकारान्तः शब्दः अस्माकं पुरतः लब्धः। समीचीनं। तत्र ऋकारान्तः शब्दः लब्धः, तर्हि अग्रे का प्रक्रिया? यथा पुंसि अस्माभिः ऋवर्णस्य स्थाने अनगादिकं क्रियते, क्रोष्टा क्रोष्टारो इत्यादीनि रूपाणि साधितानि, किं तद्वदेव अत्रापि रूपाणि भवन्ति वा अथवा कश्चन विशेषः अस्ति वा इति चेत् तत्र उच्यते। सूत्रमस्ति अग्रे, यद्यपि चतुर्थाध्याये स्त्रीलिङ्गस्थम् इदं सूत्रं नाम स्त्र्यधिकारस्थम् इदं सूत्रं, तथापि अत्र प्रसङ्गवशात् प्रक्रियानुरोधवशात् च अत्रैव व्याख्यायते इदं सूत्रं। स्त्रीलिङ्गप्रकरणे पुनः अस्य सूत्रस्य स्मरणं करिष्यते इत्यपि अस्माभिः बुद्धौ स्थापनीयं। सूत्रं वर्तते ऋन्नेभ्यो ङीप् इत्यस्ति। सूत्रे द्वे पदे स्तः, ऋन्नेभ्यः इत्येकं, ङीप् इति द्वितीयम्। ऋन्नेभ्यः इति पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः बहुवचनान्तं भवति, ङीप् इति तु प्रथमान्तं भवति। एवं किल। तर्हि तत्र व्याख्याता विग्रहं प्रदर्शयति। ऋतश्च नश्चेति द्वन्द्वः, ऋतश्च नश्च एवं किल। ततः ऋन्नेभ्यः इति बहुवचनान्ततया यदि विग्रहः कर्तव्यः तर्हि तु ऋतश्च नश्च इति न वक्तव्यं, ऋतश्च नाश्च इति वक्तव्यम्। अकारः तत्र उच्चारणार्थकः एव ग्राह्यः। एवं खलु, नः नौ नाः, अर्थात् ऋकारान्ताः सन्ति ये शब्दाः ते, नकारान्ताश्च सन्ति ये शब्दाः ते। एवं खलु। ऋतौ ऋतः, ऋतः इति बहुवचनान्तं। नः नौ नाः, नाः इत्यपि बहुवचनान्तः अत्र विग्रहवेलायां ग्राह्यः। अतः ऋतश्च नाश्च इति विग्रहः वक्तव्यः। ऋतश्च नश्च इति यदि उच्यते तथापि शक्यते, यथा परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इत्युच्यते। परतः यल्लिङ्गमस्ति तद् गृहीतुं शक्यते, परन्तु ऋतश्च नश्च इति यदा विग्रहं कुर्मः तदा तत्र बहूनां सङ्कलनं जायते एव खलु। ऋतः बहवः सन्ति, नकारः एकः वर्तते। नकारः एकः एव यदि गृहीतः तर्हि तेन एकत्वेन एव सर्वेपि नकारान्ताः शब्दाः गृहीतुं शक्याः। ऋतः इत्यत्र बहुत्वं गृहीतं चेदपि बहूनां सर्वेषामपि ऋकारान्तानां ग्रहणं भवत्येव। ऋतः इत्यत्र ऋत् परन्तु ऋतः इति पञ्चम्यन्ततया यदि वक्तव्यं तर्हि तु ऋद्भयः इति वक्तव्यं खलु। नैव द्वन्द्वार्थं तु सत्यं, द्वन्द्वार्थं तु ऋतः इति बहुवचनान्तं युज्यते। यतः द्वन्द्वः यदा कर्तव्यः तदा आदौ प्रथमान्ततया एव पदानि ग्राह्यानि खलु, ग्राह्याणि विग्रहवेलायां। ततः तत्र निष्पन्नात् रूपात्
एकत्वं वा द्वित्वं वा बहुवचनत्वं वा इति विवेकः कर्तव्यः। अतः ऋतश्च नश्च इति वक्तुं शक्यते। नाम ऋकारान्ताः ये सन्ति नकारान्तः च यः शब्दः वर्तते तत्र एकत्वेन बहुनां ग्रहणं भविष्यति। अथवा उभयत्रापि बहुत्वेन विग्रहः प्रदर्शयितुं शक्यते। ऋतश्च नाश्च, अतः व्याख्यात्रा यः विग्रहः प्रदर्शितः सोऽपि युज्यते, क्लेशो नास्ति। ऋतश्च नश्च इति, ऋतश्च नाश्च इति बहुत्वेन यदि वदामः तर्हि काचित् स्पष्टता तत्र जायते। ऋतश्च, ऋतः इत्यत्र मूलशब्दः ऋत्, तपरकरणं तत्र। नश्च अथवा नाश्च इति कथयामः तत्र मूलशब्दः न, तत्र अकारः उच्चारणार्थः, यतः न इति व्यञ्जनमेव तत्र विवक्षितम्। अतः एवं किल। अतः यतोहि तत्र बहुत्वं खलु प्रयुक्तं सूत्रकारेण ऋन्नेभ्यः, अतः तस्य बहुत्वस्य विग्रहे सङ्गत्यर्थम् एते उपायाः केचन चर्चिताः तावदेव। यद्यपि सूत्रकारः ऋन्नो ङीप् इत्यपि वक्तुं शक्नोति, समाहारद्वन्द्वं कृत्वा तस्य पञ्चम्यन्ततया ऋन्नो ङीप् अर्थात् ऋकारान्तेभ्यः नकारान्तेभ्यः अथवा ऋकारान्तात् नकारान्तात् च शब्दात् ङीप् भवति। परन्तु बहुत्वस्य प्रयोगे सूत्रकारः स्वतन्त्रः, स्वतन्त्रस्य मुनेः नियन्तुम् अशक्यत्वात् अस्माभिरेव अत्र अनुकूलः विग्रहः प्रदर्शनीयः। समीचीनम्। कथयति स्त्रियाम् इत्यधिकृतं, वयं पश्यन्तः स्मः चतुर्थाध्यायस्य प्रथमपादस्य पञ्चमम् इदं सूत्रं, तत्रैव स्त्रियाम् इति अधिकारः क्रियते। ततः सः अधिकारः अत्र आयाति। ज्ञाप्रातिपदिकात् इत्यतः प्रातिपदिकग्रहणम् अनुवृत्तं, तस्मात् प्रातिपदिकमित्यनुवर्तते। कथयति ऋन्नकारैर्विशेष्यते, नाम ऋत् अपि च न इत्यनेन सह विशेषणं भवति, अतः तदन्तविधिः। तदा ऋदन्तेभ्यः इत्यादिना मूले सूत्रार्थं पश्यन्तु। ऋदन्तेभ्यः नान्तेभ्यश्च स्त्रियां ङीप् स्यात्। ऋकारान्ताः सन्ति ये शब्दाः, नकारान्ताश्च सन्ति ये शब्दाः, तेभ्यः स्त्रीत्वविवक्षायां ङीप् प्रत्ययो भवति इति भावः। इति सूत्रार्थः। व्याख्याता अग्रे कथयति ङपावितौ इति कथयति। नाम ङीपि ङकारः यः वर्तते तस्य इति संज्ञा भवति लशक्वतद्धिते इत्यनेन। पकारः यः वर्तते तस्य हलन्त्यम् इत्यनेन च इति संज्ञा भवति। ई इत्येव अवशिष्यते। अग्रे उच्यते क्रोष्ट्र ई इति स्थिते। यणि यण तत्र क्रियते, ऋवर्णस्य स्थाने रेफः भवति। क्रोष्ट्र ई, क्रोष्ट्री। कथयति क्रोष्ट्री शब्दात् सुबुत्पत्तिः इति। क्रोष्ट्री इति शब्दः सिद्धः भवति। कथयति गौरीवद्रूपाणि इत्यतः क्रोष्ट्री इत्यादि। मूले पश्यन्तु, क्रोष्ट्री क्रोष्ट्र्यौ क्रोष्ट्र्यः इत्युदन्ताः, नाम एते उकारान्ताः शब्दाः अत्र सम्पन्नाः। तर्हि अन्यानि रूपाणि कथं? तदेव यथा गौरी अथवा नदी शब्दस्य रूपाणि भवन्ति तद्वदत्रापि रूपाणि भवन्ति इति भावः। क्रोष्ट्री क्रोष्ट्र्यौ क्रोष्ट्र्यः, हे क्रोष्ट्री ह्रस्वः भविष्यति, अन्वार्थनद्योर्ह्रस्वः। हे क्रोष्ट्र्यौ, हे क्रोष्ट्र्यः द्वितीया। क्रोष्ट्रीं क्रोष्ट्र्यौ क्रोष्ट्रीः, क्रोष्ट्र्या क्रोष्ट्रीभ्यां क्रोष्ट्रीभिः। चतुर्थी क्रोष्ट्र्यै क्रोष्ट्रीभ्यां क्रोष्ट्रीभ्यः, क्रोष्ट्र्याः क्रोष्ट्रीभ्यां क्रोष्ट्रीभ्यः। षष्ठी क्रोष्ट्र्याः क्रोष्ट्र्योः क्रोष्ट्रीणां। सप्तमी क्रोष्ट्र्यां क्रोष्ट्र्योः क्रोष्ट्रीषु। एवं रीत्या रूपाणि भवन्ति इत्युदन्ताः। अर्थात् उकारान्तेषु शब्देषु
स्त्रीलिङ्गे उकारान्तेषु शब्देषु एतावानेव विशेषः भवति, इतः बहिः विशेषः यः कोऽपि नास्ति। क्रोष्टुशब्दः यः शृगालवाची तस्य स्त्रियां कथं रूपाणि भवन्ति इति स्पष्टतायै उकारान्तेषु एव अत्र विचारः, अत्र अयं विमर्शः कृतः। यतः मूलतः तु क्रोष्टुशब्दः एव खलु तत्र, तस्य स्थाने त्रिजुदभावः भवति, स्त्रियां सर्वत्र त्रिजुदभावः एव भवति, स्त्रियां तु उकारान्तशब्दः एव न भवति इति ज्ञापनाय उकारान्तेषु अयं शब्दः अत्र पठितः, युज्यते चापि। अतः उकारान्तः सन् अयं शब्दः ऋकारान्तत्वात् ततः परं, नाम ऋकारान्तत्वप्राप्तेः अपि परम् अन्ते ईकारान्तत्वमेव प्राप्नोति इति वैशिष्ट्यम् अत्र किञ्चन भवति। समीचीनम्। अग्रे कथयति, अथ ऊदन्ताः निरूप्यन्ते, व्याख्याता कथयति, नाम इदानीं दीर्घोकारान्तः, दीर्घ ऊकारान्तः शब्दाः अधुना निरूप्यन्ते, तेषां निरूपणं क्रियते इति भावः। कथयति, आं तत्र नकारान्त, नाम ऋण्येभ्यो ङिप् इत्यत्र नकारान्तस्य उदाहरणम् अधुना न दत्तं, नाम प्रसङ्गः नास्ति इति कृत्वा, यद्यपि तत् स्त्रीलिङ्गप्रकरणे अस्माभिः पठिष्यते। यथा अभिमानिन् इति शब्दः वर्तते कश्चन नकारान्तः, तस्मात् ङिप् यदि विधीयते तर्हि अभिमानिनी, अभिमानिन्यौ, अभिमानिन्यः, तत्रापि तदेव गौरीवदेव रूपाणि भवन्ति। तेषां च चर्चा स्त्रीप्रत्ययप्रकरणे अग्रे भविष्यति। समीचीनम्। अस्तु, ऊकारान्तः निरूप्यन्ते। कथयति, व्याख्याता इङ्गितं करोति, वधूर्गौरीवदिति, मूले उक्तं वधूर्गौरीवत्, नाम गौरी इति शब्दस्य यथा रूपाणि साधितानि तद्वद् वधू इत्यस्यापि इति शब्दस्यापि रूपाणि तत्र अस्माभिः ज्ञेयानि इति भावः। एवं किल, व्यत्यासः एतावानेव वर्तते, तत्र ईकारस्य स्थाने यानि कार्याणि कृतानि तानि कार्याणि अत्र ऊकारस्य स्थाने भविष्यन्ति, अन्यत् सर्वं समानं वर्तते। कथयति व्याख्याता, वहोधश्च इत्यू प्रत्ययः, वह धातुः भवति, तस्मात् तत्र वह इत्यस्मात् कृत् प्रत्ययः ऊ प्रत्ययः भवति, वह ऊ, वह इत्यत्र यः हकारः वर्तते तस्य च धकारादेशः भवति, वध ऊ वधू इति रूपं तत्र सिद्धं भवति। हस्य धश्च, हकारः यः वर्तते तस्य धकारादेशश्च भवति इति। सम्यक्। अग्रे तत्र उच्यते, धात्ववयव उवर्णाभावान् नोवङ्, नाम अत्र यः उवर्णः वर्तते धातोः अवयवभूतः नास्ति, धातुः कः अस्ति अत्र, वः इति अस्ति। यः ऊवर्णः वर्तते सः तु प्रत्ययाल्लब्धः खलु, अतः अचिष्णुधातुपूर्वाङ्योर्यमो इत्यनेन अजादिषु विभक्तिषु परतः ऊङादेशः न भवति। कथयति, ऊकारस्य यण् वकारः इत्यादिविशेषस्तु सुगमे एव इति भावः। ऊकारस्य स्थाने वकारादेशः, तत्र गौरी इत्यत्र ईकारस्य स्थाने यकारः इति यण् यथा विहितः, तद्वदत्र ऊकारस्य स्थाने वकारः इति यण् कर्तव्यः, अन्यानि सर्वाणि कार्याणि गौरीशब्दवदेव अत्र बोद्धव्यानि। गौरीशब्दश्च ईकारान्तेषु अस्माभिः सूक्ष्मतया विस्तरेण च साधितः। तर्हि कथं रूपाणि, गौरीः गौर्यौ क्षन्तव्यः, वधूः वध्वौ वध्वः, संबोधने हे वधु हे वध्वौ हे वध्वः, द्वितीया वधूं वध्वौ वधूः,
तृतीया वध्वा वधूभ्यां वधूभिः, चतुर्थी वध्वयी वधूभ्यां वधूभ्यः, पंचमी वध्वाः वधूभ्यां वधूभ्यः, षष्ठी वध्वाः वध्वोः वधूनां, सप्तमी वध्वां वध्वोः वधूषु। इत्येवं रीत्या तत्र अन्यानि अपि रूपाणि सिद्ध्यन्ति। सम्यक्। ततः अग्रे रूपं वधूशब्दस्य रूपाणि साधितानि। अग्रे कश्चन अत्र सैद्धान्तिकः विचारः अस्ति चर्च्यमानः, तद्विषये पश्यामः। कथयति भ्रूः श्रीवदिति। नाम श्रीशब्दस्य यथा रूपाणि अस्माभिः साधितानि तद्वत् भ्रूशब्दस्यापि रूपाणि तत्र भवन्ति इति। श्रीशब्दविषये भवन्तः स्मरेयुः, तत्र नियमोऽङ्स्थानावस्त्री इति एकः विशेषः पठितः, किञ्च वामी इति च अपरः विशेषः पठितः। समीचीनम्। अतः तत्र नीतिपरतः तु विकल्पेन नदीसंज्ञा भविष्यति, वामिपरतः अपि विकल्पेन नदीसंज्ञा भविष्यति। अन्यत् सर्वमपि यथा श्रीशब्दस्य सर्वाणि रूपाणि यथा श्रीशब्दस्य दृष्टानि तद्वत् अन्यानि अत्रापि रूपाणि भविष्यन्ति भ्रूशब्दस्य। कथयति अग्रे भ्रमेश्च डूः इति डू प्रत्ययान्तोऽयं। नाम भ्रम धातुः भवति, भ्रम इति धातोः डू प्रत्ययः भवति। डू इत्यस्य ऊ इति भवति। डू इत्यस्य डित्कर्णं तत्र डित्तुसामर्थ्यात् अभस्यापि टेः लोपार्थम्। अतः भ्रम इत्यत्र यः टी भागः अस्ति कः अम्, तस्य लोपः भवति। भर उ भ्रू इति रूपम् इति शब्दः तत्र कृतप्रत्ययान्तः सिद्ध्यति। यतः उणादिप्रत्ययाः अपि कृतप्रत्ययाः भवन्ति। कृत्सु एव उणादयो बहुलम् इति पठितत्वात्, धातोः एव च तेषामपि विधानत्वात्। कथयति अचिष्णुधातुभ्रुवाम् इति उवङ् इत्यादिविशेषस्तु सुगम एव इति भावः। तर्हि कथं रूपाणि? भ्रूः भ्रुवौ भ्रुवः। समीचीनं। संबोधने हे भ्रूः हे भ्रुवौ हे भ्रुवः। द्वितीया भ्रुवं भ्रुवौ भ्रुवः। तृतीया भ्रुवा भ्रूभ्यां भ्रूभिः। चतुर्थी तत्र विकल्पेन नदीसंज्ञा, अतः भ्रुवै भ्रुवे भ्रूभ्यां भ्रूभ्यः। पंचमी भ्रुवाः भ्रुवोः भ्रुवां भ्रूभ्यां भ्रूभ्यः। षष्ठी भ्रुवाः भ्रुवः भ्रुवोः भ्रुवां भ्रूणां वामि भ्रुवां भ्रूणां। सम्यक्। सप्तमी भ्रुवां भ्रुवि भ्रुवोः भ्रूषु। इत्येवं रीत्या अत्र भ्रूशब्दस्यापि रूपाणि अस्माभिः अवगन्तव्यानि। समीचीनम्। अग्रे कश्चन विचारः इतोपि अत्र उच्यमानः वर्तते। कथयति सुशोभना भ्रूः यस्याः सा सुभ्रूः इति। बहुव्रीहिः वर्तते, एवं खलु? शोभना भ्रूः यस्याः सा सुभ्रूः। कथयति अस्त्री प्रत्ययान्तत्वात् गोस्त्रियोर्विसर्जनस्य इति ह्रस्वो न भवति इति। स्त्री प्रत्ययः अत्र नास्ति, अत्र तु डु प्रत्ययः भवति। स च कथं भवति इति अस्माभिः पूर्वं पठितं खलु। सम्यक्। कथयति नेवङ्स्थानावस्थिति इति भ्रूशब्दस्य तदन्तस्य च निषेधात् नदीत्वन्न, नाम अत्रापि नदीत्वन्न भवति। ततश्च अम्बार्थनद्योर्ह्रस्व इत्यादि नदीकार्यन् नेति इति अभिप्रेत्य आह हे सुभ्रूः इति। नाम हे सुभ्रूः, तत्र सम्बोधने हे सुभ्रूः इत्येव भवति इति भावः।
एवं खलु हे सुभ्रुः हे सुभ्रुवौ हे सुभ्रुवः प्रथमा तु सुभ्रुः सुभ्रुवौ सुभ्रुवः एवं किल सुभ्रुवं सुभ्रुवौ सुभ्रुवः सुभ्रुवा सुभ्रुवुभ्यां सुभ्रुभिः सुभ्रुवै सुभ्रुवे एवं किल अत्रापि विकल्पेन अन्यानि रूपाणि सर्वाणि पूर्ववदेव हे सुभ्रुवे क्षन्तव्यः चतुर्थी सुभ्रुवै सुभ्रुवे सुभ्रुवुभ्यां सुभ्रुभ्यः सुभ्रुवाः सुभ्रुवः सुभ्रुभ्यां सुभ्रुभ्यः सुभ्रुवाः सुभ्रुवः सुभ्रुवोः सुभ्रुवां सुभ्रूणां सुभ्रुवां सुभ्रुवि सुभ्रुवोः सुभ्रूषु इत्येवं रीत्या रूपाणि भवन्ति। अत्र कश्चन विशेषः अस्ति। तं विशेषं श्वः अथवा अग्रिमे पाठे वयं द्रक्ष्यामः। अद्य तावत् एतावदेव अत्र अस्य पाठस्य उपसंहरणं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अजन्तस्त्रीलिङ्गप्रकरणस्य अस्य अस्माकं क्रमे अयं तत्र षोडशः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।